गोमातको अद्गुते अस्तलक्ष्मी तो समेत लक्ष्मी नारायण स्वामी दारिदी ओम तो तच्छमिर आपनी माँ हैं कहाँ तुम एक न्याजा कहाँ तुम एक न्या पताये दैवी स्वस्तिरस तुना हाँ स्वस्तर मानुष है प्याहा और ठंडे कहाँ अस्तु तद्गु सर्वम् यत्र गोतम यत्र पादस्य विश्वभूतानि त्रिपादस्य अमृतं दिवि त्रिपादोद्भवं दै पुरुषः पादस्य हवात्मनः ततो विश्वं व्यक्रामतो सिजातमग्रतः तेन देवा अयजन्ता साध्यारशयश्चये तस्मात् प्रकदादिकम अशोकस्तामिष्टग्रेवाद्ययानो आरण्यान् ग्राम्याष्टजये तस्मा आद्यज्ञात् सर्वहुतः अरहो मेरुतिश श्रोत्रा आतू पयन्न वेदाह वेदं पुरुषं महांतम आदित्यवर्णतम पारे सर्वानि रूपाणि विचित्यन्ति धर्माणि प्रथमान्या सन् देहनागम् अहिवानस जन्ते यत्र पूर्व्ये साध्या सन्ति देवाः अध्यसंभूतं पृथ्वीयसा आच्छा विश्वकर्मण सम्वर्ततादि

अजायमानो बहुधा विजायते तस्य वेदा परिजानयते योनिम् मरीचिना पदमिच्छन्ति वेदसह यो देवे भ्यावादपति पुरोहितः पूर्वो यो देवा अग्रेतदब्रुवन्नम् ्राह्मणो विद्या तस्य देवा असनुमसे गिरीश्व लक्ष्मीश्च पत्न्यो असो रात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टम् मनीषाण तच्छय्यो रावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवीयामवर्णाम् तामिहो पद्वये श्रियम् चन्द्राम् प्रभासाम् यशसाज्वलन्तीम् श्रियम् लोके देपदुष्टामुदानाम् ताम् पद्मिनीमीम् शरणमहम् प्रपद्ये अलक्ष्मीर्मेनस्य नस्य ताम् आदित्यवर्णे तपसोऽखि जातो वनस्पतिस्तव वृक्षोऽध्वः तस्य फलानि तपसामदन्तु मायान्तरायाश्च बाह्याः लक्ष्मीः उपैतु माम् देव सह कीर्तिश्च सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिम् ददातु मे

अलक्ष्मीर्मेण्यतो मनसः काम वा कोतिम् वाचः सत्यमशीमहि पशोनागुम् रूपमन्नस्य मजि श्रे श्रयताम् यशः कर्तरेण प्रजाभूतामयि सम्भव कर्दमा श्रियम् वाशय मे कुले मातरम् पद्ममालिने आपस्रजन्तु स्निग्धानि चिक्ली तव गृहे निज देवी मातरम् श्रियम् वासय मे कुले आर्द्राम् पुष्करिणीम् पुष्टिम् शृङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदोपमावहा आर्द्राम् यः करिणीम् यष्टिम् सुपर्णाम् हेममालिनीम् सूर्याम् जातवेद ममावह यीम् लक्ष्मीतवेदो ममावहातवेदो लक्ष्मीमनपगामिनी यस्याम् <laughs> हिरण्यम् प्रभो दङ्गाको दास्योऽस्वान् विन्देयम् पुरुषानहम् यश्रुतिः प्रयतो भूत्वा भूयादाज्यमन्वहम् श्रियः पञ्चदशज्जनातो